यक्षप्रश्नः गद्यकथा तृतीयम् अनुवर्तनं वर्णक्रमः कथाश्रावणं कृष्णवर्णेन वैशम्पायन जनमेजयसम्बद्धं रक्तवर्णेन सम्भाषणं नीलवर्णेन लेखिकावचनं हरितवर्णेन। इदानीं पर्यन्तं पाण्डवाः वने सन्ति। युधिष्ठिरस्य आज्ञया अग्रे नकुलः गच्छति। अग्रे अथ युधिष्ठिरः भीमं वदति, तव अनुजाः नकुलः सहदेवः अर्जुनः च जलाय गताः। हे भारत, त्वं तान् आनय, जलम् अपि आनय इति। भीमः तथा इति वदति। यस्यां दिशि अनुजाः गतवन्तः तस्यां भीमः अपि गच्छति। तत्र भूमौ पतितान् अनुजान् पश्यति। भीमः दुःखितः, पिपासा अधिका, परन्तु चिन्तयति, एतत् महत् कार्यं कस्यचित् यक्षस्य वा राक्षसस्य वा एव। मया अवश्यं युद्धं करणीयं। प्रथमं तु जलं पिबामि इति। सः अपि सरोवरं प्रविशति। यक्षः वदति, हे तात, जलं मा पिब, एतद् मम जलं। प्रश्नान् पृच्छामि, उत्तराणि वद, अनन्तरं यावत् इच्छसि तावत् जलं पिब, नय च इति। वैशम्पायनः अग्रे वदति। एवं सूचितः भीमः आकाशवाण्याः आज्ञां तिरस्करोति। जलं पिबति, पीत्वा भूमौ पतति। दीर्घकालः अतीतः, भीमः न प्रत्यागतः। तेन युधिष्ठिरः दुःखितः अभवत्। सः वनं प्रति गच्छति। वने हरिणाः, वराहाः, खगाः, भ्रमराः च सन्ति। युधिष्ठिरः हेमजालम् इव शोभमानं सुन्दरं सरोवरं पश्यति। विश्वकर्मा स्वयं तं सरोवरं रचितवान् इव अस्ति। भिन्नानि पुष्पाणि, सस्यानि, वृक्षाः च सन्ति। श्रान्तः चेदपि युधिष्ठिरः सुन्दरं सरोवरं विस्मयेन पश्यति। युधिष्ठिरः पतितान् वीरान् अनुजान् पश्यति। अर्जुनस्य बाणाः समीपे पतिताः सन्ति। भीमः, नकुलः, सहदेवः च पतिताः सन्ति। दुःखात् युधिष्ठिरस्य शरीरम् उष्णीभवति। निःश्वासः अपि उष्णः अस्ति। कः मारितवान् एतान् इति चिन्तयति। एतेषां शरीरेषु कस्मात् शस्त्रात् व्रणं नास्ति। पङ्के अन्यस्य पदचिह्नं न पश्यामि। यः कोऽपि एतत् कार्यं कृतवान् सः महान् एव। सः कः? एतत् कथं जातं? चिन्तयामि। परन्तु प्रथमं जलं पिबामि। एतत् दुर्योधनस्य कार्यं किम्? तस्य मातुलस्य गान्धारराजस्य गूढं किमपि कार्यं किम्? तादृशः दुर्जनः कुकर्म कर्तुं शक्नोति एव इति युधिष्ठिरः चिन्तयति। प्रायः जले विषम् अपि नास्ति। अनुजानां मुखानि नीललोहितानि न जातानि इत्यपि चिन्तयति। यमं विहाय अन्यः कः अनुजान् पातयितुं शक्नोति? एवं चिन्तयन् युधिष्ठिरः जलं प्रविशति। तदा एव आकाशात् ध्वनिं शृणोति। अनुवर्तिष्यते।